यस्यांके च विभाति भूधर सुता देवापगमस्तके भाले बाल विधुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूते विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशंकरः पातु माम्। यस्यांके च विभाति भूधरसुता देवापगमस्तके फाले बालविधर्गले च गरलं यस्य रसे व्यालराट् सोऽयं भूते विभूषणाः सुरपराः सर्वाधिपाः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशंकरः पातु माम्। यस्यांके च विभाति भूधरसुता देवापगमस्तके भाले बाला विधुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूते विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वागतः शिवः शशिनिभः श्रीशंकरः पातु माम्। यस्यांके च विभाते भूधरसुता देवापगमस्तके भाले बाला विधुर्गले च गरलं बाला विधुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूते विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशंकरः पातु माम्। ॐ यस्यांके च विभाते भूधरसुता देवापगमस्तके भाले बाला विधुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूते विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशंकरः पातु माम्। यस्यांके च विभाति भूधरसुता देवापगमस्तके भाले बाला विधुर्गले च गरलं यस्य रसे व्यालराट् सोऽयं भूते विभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशंकरः पातु माम्।